कल्पवृक्षायते निम्बः। वृक्षशास्त्रे निम्बपर्णानां नाम मीलिया अजाडीराच्चा इति। अस्माकं देशे विशेषतया दक्षिणभारते साम्प्रदायिककारणेन बहुषु सन्दर्भेषु निम्बपर्णस्य उपयोगः परम्परया क्रियमाणः अस्ति। दुष्टशक्तिं दूरीकर्तुं निम्बपर्णानां सामर्थ्यम् अस्ति इति अस्माकं पूर्वजानां विश्वासः। तेषां विश्वासः यथार्थः अस्ति इति एषः विषयः आधुनिकविज्ञानस्य संशोधनैः दृढीकृतः अस्ति। रोगप्रसारकाणां कृमिकीटकानां नाशने निम्बपर्णस्य गन्धस्य रसस्य च सामर्थ्यम् अस्ति इति श्रूयते। निम्बवृक्षस्य सर्वेषु अवयवेषु अपि औषधीयगुणाः सन्ति। निम्बवृक्षस्य त्वचा निर्मितं कषायं वैद्याः प्राचीनज्वरस्य औषधरूपेण यच्छन्ति। गर्भिणी यदि निम्बस्य किसलयं भक्षयति तर्हि शिशोः मातुः च रोगनिरोधकशक्तिः वर्धते इति श्रूयते। एवं निम्बवृक्षस्य अपूर्वैः औषधीयगुणैः युक्तः सन् कल्पतरुः इव एव अस्ति।